तपो भिक्षेण पापानां शान्तानां वेतरागिणां मुमुक्षूणामपेक्षोऽयम् आत्मबोधो विधीयते बोधोऽन्यसाधनेभ्यो हि साक्षान्मोक्षैकसाधनम् पाकस्य वह्निव ज्ञानम् विना मोक्षो न सिध्यति अविरोधितया कर्म नाविद्याम् विनिवर्तयेत् विद्या विद्याम् निहन्त्येव तेजस्तिमिरसङ्गवत् परिच्छिन्न इवाज्ञानात् तन्नाशे सति केवलः स्वयं प्रकाशते ह्यात्मा मेघापायेंशुमानिव अज्ञानकलुषम् जीवम् ज्ञानाभ्यासाद्विनिर्मलम् कृत्वा ज्ञानम् स्वयम् नश्येत् जलम् कतकरेणुवत् संसारस्वप्नतुल्यो हि रागद्वेषादिसङ्कुलः स्वकाले सत्यवद्भाति प्रबोधे सत्यसद्भवे तावत् सत्यम् जगद्भाति शुक्तिकारजसं यथा यावन्न ज्ञायते ब्रह्म सर्वाधिष्ठानमद्वयम् उपादानेऽखिलाधारे जगन्ति परमेश्वरे सर्गस्थितिलयां यान्ति बुद्बुदानीव वारिणी चिदात्मन्यनुस्यूते नित्ये विष्णौ प्रकल्पिताः व्यक्तयो विविधाः सर्वाः हाटके कटकादिवत् यथाकाशो हृषीकेशः नाना उपाधिगतो विभुः तद्भेदाद्भिन्नवद्भाति तन्नाशे केवलो भवे नाना उपाधिवशादेव जातिवर्णाश्रमादयः आत्मन्यारोपितास्तोये रसवर्णादिभेदवत् पञ्चीकृतमहाभूत सम्भवम् कर्म सञ्चितम् शरीरम् सुखदुःखानाम् भोगायतनमुच्यते पञ्चप्राणमनो बुद्धि दशेन्द्रियसमन्वितम् अपञ्चीकृतभूतोत्थम्
सूक्ष्मांगं भोगसाधनं अनाद्य विद्या निरुवाच्य कारणोपाधिरुच्यते उपाधित्रितयादन्यम् आत्मानं अवधारयेत् पञ्चकोशादियोगेन तत्तन्मयैव स्थितः शुद्धात्मा नीलवस्त्रादि योगेन स्फटिको यथा वपुस्तुषादिभिः कोशैः युक्तं युक्त्यावघाततः आत्मानमन्तरं शुद्धं विविच्यात्तण्डुलं यथा सदा सर्वगतोऽप्यात्मा न सर्वत्रावभासते बुद्धौ एवावभासेत स्वच्छेषु प्रतिबिम्बवत् देहेन्द्रियमनोबुद्धि प्रकृतिभ्यो विलक्षणम् तद्वृत्तिसाक्षिणम् विद्यात् आत्मानम् राजवत्सदा व्यापृतेषु इन्द्रियेषु आत्मा व्यापारी वा अविवेकिना दृश्यते भ्रेषु धावत्सु धावन्निव यथा शशी आत्मचैतन्यमाश्रित्य देहेन्द्रियमनोधियः स्वकीयार्थेषु वर्तन्ते सूर्यालोकं यथा जनाः देहेन्द्रियगुणान् कर्माणि अमले सच्चिदात्मनि अभ्यस्यन्ति अविवेकेन गगने नीलतादिवत् अज्ञानात्मानसोपाधेः कर्तृत्वादीनि चात्मनि कल्प्यन्तेऽम्बुगते चन्द्रे चलनादि यथाम्भतः रागेच्छा सुखदुःखादि बुद्धौ सत्याम् प्रवर्तते सुषुप्तौ नास्ति तन्नाशे तस्माद्बुद्धेस्तु नात्मनः प्रकाशोऽर्कस्य तो यस्य शैत्यमग्नेर्यथोष्णता स्वभावः सच्चिदानन्द नित्यनिर्मलतात्मनः आत्मनः सच्चिदंशश्च बुद्धेर्वृत्तिरिति द्वयम् संयोज्य चाविवेकेन जानामीति प्रवर्तते आत्मनो विक्रिया नास्ति बुद्धेर्बोधो न जात्वपि जीवः सर्वमलम् ज्ञात्वा ज्ञाता द्रष्टेति मुह्यति रज्जुसर्पवदात्मानम् जीवम्
ज्ञात्वा भयं वहेत् नाहं जीवः परात्मेति ज्ञातश्चेत् निर्भयो भवेत् आत्मावभासयत्येकः बुद्ध्यादीनिन्द्रियाण्यपि दीपो घटादिवत्स्वात्मा जडैस्तैर्नावभास्यते स्वबोधे नान्यबोधे च बोधरूपतयात्मनः न दीपस्य अन्यदीपेच्छ यथा स्वात्मप्रकाशने निषिध्य निखिलोपाधीन् नेति नेतीति वाक्यतः विद्यात् ऐक्यम् महावाक्यैः जीवात्मपरमात्मनोः आविद्यकम् शरीरादि दृश्यम् बुद्बुदवक्षरम् एतद्विलक्षणम् विद्यात् अहम् ब्रह्मेति निर्मलम् देहान्यत्वात् न मे जन्म जराकर्ष्यलयादयः शब्दादिविषयैः सङ्गः निरेन्द्रियतया न च अमनस्त्वान्न मे दुःख रागद्वेषभयादयः अप्राणो ह्यमनाशुभ्रः इत्यादिश्रुतिशासनाद् निर्गुणो निष्क्रियो नित्यो निर्विकल्पो निरञ्जनः निरुविकारो निराकारो नित्यमुक्तोऽस्मि निर्मलः अहमाकाशवत् सर्वम् बहिरन्तर्गतोच्युतः सदा सर्वतमः शुद्धः निःसङ्गो निर्मलोऽचलः नित्यशुद्धविमुक्तैकम् अखण्डानन्दमद्वयम् सत्यम् ज्ञानमनन्तम् यत् परम् ब्रह्माहमेव तत् एवम् निरन्तराभ्यस्ता ब्रह्मैवास्मीति वासना हरति अविद्याविक्षेपान् रोगान् इव रसायनम् विविक्तदेशे आसीनः विरागो विदितेन्द्रियः भावयेत्येकमात्मानम् तमनन्तमनन्यधीः आत्मन्येवाखिलम् दृश्यम् प्रविलाप्य धिया सुधीः भावयेत्येकमात्मानम् निर्मलाकाशवत् सदा रूपवर्णादिकम् सर्वम् विहाय परमार्थवित् परिपूर्णसिदानन्द स्वरूपेणावतिष्ठते ज्ञातृज्ञानज्ञेयभेदः परेनात्मनि विद्यते
चिदानन्दैकरूपत्वात् दीप्यते स्वयमेव हि एवमात्मारणो ध्यानम् मथने सततं कृते उदितावगतिर्ज्वाला सर्वज्ञानेन्धनं दहे अरुणेनेव बोधेन पूर्वं संतमसे कृते तत आविर्भवेदात्मा स्वयमेवंशुमानिव आत्मा तु सततं प्राप्तोपि अप्राप्तवत् अविद्यया तन्नाशे प्राप्तवद्भाति स्वकण्ठाभरणं यथा स्थाणौ पुरुषवद्भ्रान्त्या कृता ब्रह्मणि जीवता जीवस्य तात्विके रूपे तस्मिन् दृष्टे निवर्तते तत्त्वस्वरूपानुभवात् उत्पन्नं ज्ञानमञ्जसा अहं ममेति चाज्ञानं बाधते दिग्भ्रमादिवत् सम्यग् विज्ञानवान् योगी स्वात्मन्येवाखिलं जगत् एकं च सर्वमात्मानम् ईक्षते ज्ञानचक्षुषा आत्मैवेदं जगत्सर्वम् आत्मनोऽन्यन्न विद्यते मृदो यद्वद्घटादीनि स्वात्मानं सर्वमीक्षते जीवन्मुक्तस्तु तद्विद्वान् पूर्वोपाधिगुणान् त्यजेत् सच्चिदानन्दरूपत्वात् भवेद्भ्रमरकेटवत् तीर्त्वा मोहार्णवं हत्वा रागद्वेषादिराक्षसान् योगी शान्तिसमायुक्तः आत्मा रामो विराजते बाह्या नित्यसुखासक्तिं हित्वात्मसुखनिर्वृतः घटस्तदीपवत्स्वस्थः त्वान्तरेव प्रकाशते उपाधिस्तोऽपि तद्धर्मैः अलिप्तो व्योमवन्मुनिः सर्वविन्मूढवत्तिष्ठेत् असक्तो वायुवच्चरेत् उपाधिविलयाद्विष्णौ निर्विशेषं विशेन्मुनिः जले जलं वियद्व्योम्नि तेजस्तेजसि वा यथा यल्लाभात्नापरो लाभो यः सुखान्नापरं सुखम् यज्ज्ञानात्नापरं ज्ञानम् तद्ब्रह्मेत्यवधारयेत् यद्दृष्ट्वा नापरं दृश्यं यद्भूत्वा न पुनद्भवः यज्ज्ञात्वा नापरं ज्ञेयं तद्ब्रह्मेत्यवधारयेत्
तिर्यगोर्ध्वमधःपूर्णम् सच्चिदानन्दमद्वयम् अनन्तम् नित्यमेकम् यत् तद्ब्रह्मेत्यवधारयेत्। अतद्व्यावृत्तिरूपेण वेदान्तैर्लक्ष्यते द्वयम् अखण्डानन्दमेकम् यत् तद्ब्रह्मेत्यवधारयेत्। अखण्डानन्दरूपस्य तस्यानन्दलवाश्रिताः ब्रह्माद्यास्तारतम् येन भवन्त्यानन्दिनोऽखिलाः। तद्युक्तमखिलम् वस्तु व्यवहारस्तदन्वितः तस्मात् सर्वगतम् ब्रह्म क्षीरे सर्पिरिवाखिले। अनन्वस्तूलमस्रस्वम् अदीर्घमजमव्ययम् अरूपगुणवर्णाख्यम् तद्ब्रह्मेत्यवधारये। यद्भासा भास्यतेऽर्कादि भास्यैर्यत्तु न भास्यते येन सर्वमिदम् भाति तद्ब्रह्मेत्यवधारये। स्वयमन्तर्बहिर्व्याप्य भासयन्नखिलम् जगत् ब्रह्म प्रकाशते वह्नी प्रतप्तायस पिण्डवत्। जगद्विलक्षणम् ब्रह्म ब्रह्मणोऽन्यन्न किञ्चन ब्रह्मान्यद्भाति चेन्मिथ्या यथा मरुमरीचिका। दृश्यते श्रूयते यद्यद् ब्रह्मणोऽन्यन्न तद्भवेत् तत्त्वज्ञानाच्च तद्ब्रह्म सच्चिदानन्दमद्वयम्। सर्वगम् सच्चिदात्मानम् ज्ञानचक्षुर्निरीक्षते अज्ञानचक्षुर्नेक्षेत भास्वन्तम् भानुमन्धवत्। श्रवणादिभिरुद्दीप्त ज्ञानाग्निपरितापितः जीवः सर्वमलान्मुक्तः स्वर्णवद्योतसे स्वयम्। हृदाकाशोदितो ह्यात्मा बोधभानुस्तमोपहृत् सर्वव्यापी सर्वधारी भाति भासयतेऽखिलम्। दिग्देशकालादि अनपेक्ष सर्वगम् शीतादिहृन्नित्यसुखम् निरञ्जनम्। यस्वात्मतीर्थम् भजते विनिष्क्रियः स सर्ववित् सर्वगतोऽमृतो भवेत्।